गोपिका जीवनस्मरणं गोविन्द गोविन्द श्रीहरये नमः। वैकुण्ठवर्तितफलोदभवत्प्रसादात् अम्भोजयोनिरसृजत् किल जीवदेहान् स्थास्तूनि पूर्गमयानि तदा तिरश्चां जातिर्मनुष्यनिवहानभिदेव भेदान् ग्रहास्मि मतिरागविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधां ससृष्ट्वा उत्तामतामसपदार्थविधानधूनः धेने त्वदीयचरणस्मरणं विसुत्यै तावत्ससर्ज मनसा सनकं सनन्तं भूयः सनातनमुनिं च सनत्कुमारं ते सृष्टिकर्मणि दुदेन नियस्यमाणाः त्वत्पादभक्तिरसिका जगृहुर्नवाणि तावत्प्रकोपमुदितं प्रतिरुन्धतोऽस्य भ्रूमत्यदोचनि मृडो भवते कदेशक नामानि मे गुरुपदानि च विरिञ्चेत् आदौ रुरोध किल तेन सरुद्रनामा एकादशाक्वयदया च विमिन्नरूपं रुद्रं विधाय दयिता वनिदाश्च तत्त्वा तावन्यदत्त च पदानि भवत्प्रणुन्नः प्राह प्रजाविरचनाय ससादरं तं रुद्राभिशिष्टभयता कृतिरुद्रशङ्क सम्पूर्यमाण भुवनत्रयभीतचेताः मामा प्रजासृदभश्चरमङ्गलायेति आचष्टतं कमलभूर्भवदीरिदात्मा तस्यादसर्करसिकस्य मरीचिरत्रिः तत्राङ्गिराक्रतुमुनि पुलहः पुलस्त्यः अङ्गादजायत प्रकुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः धर्मादिकान् अभिसृजन्नदकर्ममं च वाणीं विधाय विधिरङ्गजसङ्कुलोऽभूत् त्वत्पोदितैः सनकदक्षमुखैस्तनूजैः उत्पोदितश्च विरराम तमो विमुञ्चन् वेदान् पुराणनिबकानपि सर्वविद्याः गुर्वन्निजाननगणाचतुराननोऽसौ पुत्रेषु देषु विनिधाय ससर्गवृत्तिः अप्राप्नुवं स्तव पदाम्बुजमाश्रितोऽभूत् जानन्नुभायमतदेकमजो विभज्य श्रीभुं सभावमवचन् मनुदत्वदूप्यां धाप्यां च मानुषकुलानि विभत्तयं स्वं गोविन्दमारुतपुरेश निरुन्दिरोकान् गोपिका जीवनस्मरणं गोविन्द गोविन्द श्रीहरये नमः।